జై శ్రీకృష్ణ శ్రీమన్నారాయణేమో రెండో దశకం. సూర్యస్పర్ధి కిరీటమూర్ధ్వతిలక ప్రోద్భాసి ఫాలాంతరం కారుణ్యకులనేత్రమాద్రహసితోల్లాసం సునాసాఫుటం గండోద్యన్మకరాభకుండలయుగం కంఠోజ్వలత్కౌస్తుభం त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममः रत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारिपङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनीम् आलम्भे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याभत कष्टमच्युत विभो त्वद्रूपमानोज्ञकप्रेमस्थैर्यमयादचापलबलान् चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेति अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरस सक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयिता प्रस्तावदत्तादरा एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनं त्वद्रूपं परिचित्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकं व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयाद्भृशोत्तमतरो योगीश्वरै गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेमप्रकर्षात्मिका भक्तिः निःश्रममेव विश्वपुरुषैः लभ्या रमावल्लभा निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधं तद्दूरेत्यफलं यदौपनिषदा ज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसि श्रेयसि अध्यायासकराणि कर्मपटलानि आचर्य निर्यन्मलाः
बोधे भक्तिपथे धवापि उचितताम् आयान्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुः ब्रह्माख्यमन्ये पुनः चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् आक्लेशतस्तन्वती सद्यसिद्धिकरी जयत्ययि विभो तैवास्तु मे त्वत्पदप्रेमप्रौढि रसार्द्रता द्रुततरं वातालयाधीश्वरा। श्रीकृष्णाय परब्रह्मणे नमः। నారాయణ అఖిల గురో భగవన్నమస్తే. భగవద్రూప భక్తి మహత్యము అను 2వ దశకం సమాప్తం. జై శ్రీకృష్ణ.